शुक्रवार सुबह 8 से। प्रधानमंत्री नरेंद्र मोदी अद्य अहमदाबादे वाइब्रेंट गुजरात ग्लोबल ट्रेड शो इत्येतस्याः प्रदर्शन्याः शुभारम्भं कुर्यात्। तावत् बुधवासरे प्रधानमंत्री वाइब्रेंट गुजरात ग्लोबल समिट इत्येतस्य शिखरसम्मेलनस्य 10मं संस्करणमपि उद्घाटयेत्। राष्ट्रपतिपदासीना द्रौपदी मुर्मु अद्य गतवर्षीयान् राष्ट्रिय खेल पुरस्कारान् प्रदास्यति। सात्विक साईराज चिराग शेट्टी इत्येतस्मै बैडमिंटन युगलाय प्रदास्यते मेजर ध्यानचंद खेल रत्न पुरस्कारः। तत्रैव मोहम्मद शमी शीतलदेवीं च समेत्य 26 क्रीडकाः अर्जुन पुरस्कारेण सम्मानयिष्यन्ते। मुख्य निर्वाचनायुक्तस्य राजीव कुमारस्य नेतृत्वे निर्वाचनायोगदलम् आन्ध्रप्रदेशं गतम् अस्ति। राज्ये आगामि लोकसभा निर्वाचन विधानसभा निर्वाचनपराणां सज्जतानां करिष्यति समीक्षाम्। SBI इति बैंकस्य अनुसन्धानप्रतिवेदनानुसारं गतेषु 8 वर्षेषु देशे व्यक्तिगत आय असमानतायां महत्वपूर्णा उपचितिः समङ्किता। 37.3% करदातृणः अल्पाय प्राप्तकर्तृसमूहात् निष्क्रम्य अधिकाय समूहे सम्मिलिताः। उत्तरभारते शैत्यप्रकोपः प्रवर्धमानः। ऋतुविज्ञानविभागानुसारेण अधुना अपि प्रवहेत् शीतवायुः। विविधराज्येषु निहारकारणेन सामान्यं जनजीवनम् अस्ति प्रभावितम्। भारत ऑस्ट्रेलिया देशयोः महिला क्रीडादलयोः मिथः अद्य भवेत् तृतीया अन्तिमा च T20 स्पर्धा। उभयोः दलयोः दृष्टिः श्रृङ्खलां जेतुम् अधुना तु 1-1 इत्यङ्कैः अस्ति श्रृङ्खलायां समस्तरः। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। गुजरात यात्रारतः प्रधानमंत्री नरेंद्र मोदी अद्य गांधीनगरे स्थितं महात्ममन्दिरं गच्छेत्। तत्र प्रधानमंत्री वैश्विकनेतृभिः समं द्विपक्षीयोपवेशनं समाचरेत्। ततः अनन्तरं प्रधानमंत्री शीर्ष वैश्विकसमवायानां मुख्यकार्यकार्यधिकारिभिः समं मन्त्रणां समाचरेत्। एतदतिरिच्य प्रधानमंत्री नरेंद्र मोदी अद्य मध्याह्ने गांधीनगरे वाइब्रेंट गुजरात ग्लोबल ट्रेड शो इत्येतस्याः प्रदर्शन्याः उद्घाटनं कुर्यात्। तावत् प्रधानमंत्री नरेंद्र मोदी श्वः अर्थात् जनवरी मासस्य 10मे दिनाङ्के प्रातःकाले गांधीनगरस्य महात्ममन्दिरे ऐषमः वाइब्रेंट गुजरात ग्लोबल समिट इत्येतं शिखरसम्मेलनम् उद्घाटयिष्यति। ततः अनन्तरं सः शीर्षस्तरीयाणां वैश्विकसमवायानां मुख्यकार्यकार्यधिकारिभिः समं सम्मेलनं समाचरिष्यति। ततः च प्रधानमंत्री गिफ्ट सिटी इत्यत्र उपेत्य सायं ग्लोबल फिनटेक लीडरशिप फोरम इत्येतस्य व्यापारजगतः प्रमुखैः गणमान्यैः समं चर्चां समाचरिष्यति। राष्ट्रपतिपदासीना द्रौपदी मुर्मु अद्य 23-2000 राष्ट्रियखेलपुरस्कारान् प्रदास्यति। भारतस्य उत्तमाय बैडमिंटन क्रीडायुगलाय सात्विक साईराज, रंकीरेड्डी अथ चिराग शेट्टी इत्येताभ्यां मेजर ध्यानचंद खेलरत्न पुरस्कारः प्रदास्यते। तत्रैव एकदिवसीय क्रिकेट विश्वचषक स्पर्धायां भद्रप्रदर्शकाय मोहम्मद शमी इत्येतस्मै अथ पैरा एशियन क्रीडासु लक्ष्यवेधिकां शीतलदेवीं समेत्य 26 क्रीडकेभ्यः अर्जुन पुरस्कारः प्रदास्यते। एतदतिरिच्य अन्यक्रीडासु उत्कृष्टप्रशिक्षकेभ्यः द्रोणाचार्य पुरस्काराः 8भ्यः प्रदास्यन्ते। राष्ट्रीय खेल पुरस्कार विजेतारः क्रीडकाः अद्य मंगलवासरे राष्ट्रपतिभवने निमन्त्रिताः सन्ति। एतैः विशेषसमारोहे राष्ट्रपतिना सम्मानयिष्यन्ते।
इतः पूर्वं गतरात्रौ केन्द्रीयः खेलमन्त्री अनुरागसिंह ठाकुरः क्रीडकान् रात्रिभोजनाय आमन्त्रितवान् आसीत्। अत्रावसरे केन्द्रीयमन्त्री क्रीडकाणाम् अनुभवान् श्रुतवान् अथ च राष्ट्रियखेलपुरस्कारप्राप्तवद्भ्यः क्रीडकेभ्यः शुभकामनाः अपि प्रदत्तवान्। रक्षामन्त्री राजनाथसिंहः जनवरी मासस्य 10 दिनाङ्कम् अर्थात् श्वः पर्यन्तं ब्रिटेन् यात्रायां भविष्यति। राजनाथसिंहस्य ब्रिटेन् देशीया एषा यात्रा एतदर्थं महत्त्वपूर्णा अस्ति यतोहि 22 वर्षाणाम् अनन्तरं कस्यापि भारतीय रक्षामन्त्रिणः एषा प्रथमा ब्रिटेन् यात्रा अस्ति। रक्षामन्त्रिणः अनया यात्रया उभयोः देशयोः द्विपक्षीयसम्बन्धाः दृढाः भवेयुः। यात्रावधौ रक्षामन्त्री तत्रत्येन स्वीयसमकक्षेण ग्राण्ड् शाप्स् इत्यनेन सह द्विपक्षीयम् उपवेशनं कुर्यात्। तत्र सुरक्षा औद्योगिकसहयोग प्रभृतिषु व्यापकविषयेषु चर्चा भवेत्। प्रधानमन्त्री नरेन्द्र मोदी गतदिने दृश्यश्रव्यमाध्यमेन विकसितभारतसङ्कल्पयात्रायाः लाभार्थिभिः सह संवादं कृतवान्। अत्र कार्यक्रमे समग्रदेशात् विकसितभारतसङ्कल्पयात्रासम्बद्धाः सहस्राधिकाः लाभार्थिनः सम्मिलिताः अभवन्। विकसितभारतसङ्कल्पयात्रा समग्रदेशे प्रवर्तमाना अस्ति, यस्याः उद्देश्यं प्रशासनस्य प्रमुखयोजनासु पूर्णतावाप्तिः अस्ति। वस्तुतः एतन्माध्यमेन सुनिश्चितं भवेत् यत् एतासां योजनानां लाभः सर्वान् लक्षितलाभार्थिनः यावत् समयबद्धरीत्या प्राप्नुयात् इति। प्रधानमन्त्री स्वीये सम्बोधने उक्तवान् यत् विकसितभारतसङ्कल्पयात्रायाः सर्वतः महद् उद्देश्यं प्रशासनयोजनानां लाभः वञ्चितान् यावत् प्रापणम् अस्ति। सः उक्तवान् यत् मोदी की ग्यारंटी इति मोदी प्रत्याभूतिवाहनं ग्रामं ग्रामं गच्छत् अस्ति, अथ च प्रशासनेन जनसम्पर्कः स्वदायित्वरूपेण स्वीक्रियते इति। छोटी छोटी जरूरतों का ये संघर्ष देश में गरीबों को, किसानों को, महिलाओं को और युवाओं में इन लोगों को सबसे अधिक रहा है। हमारी सरकार चाहती है कि वर्तमान और भावी पीढ़ियों को वैसा जीवन जीना न पड़े। आपके पूर्वजों को जो मुसीबतें झेलने पड़ी, आपके बुजुर्गों को जो कठिनाइयां झेलनी पड़ी, वो आपको झेलनी न पड़े। यही मकसद से हम इतनी मेहनत कर रहे हैं। केन्द्रीयः सूचना प्रसारण मन्त्री अनुरागसिंह ठाकुरः उक्तवान् यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः प्रशासने निर्धनकल्याणपरकाः अनेकाः योजनाः सञ्चालितं गताः। कांग्रेस दलेन यत् कार्यं 70 वर्षेषु अपि नैव समाचरितं, ततः अधिकं मोदी प्रशासनेन 10 वर्षेषु एव सम्पादितम् अस्ति। अनुरागसिंह ठाकुरः उक्तवान् यत् देशे प्रत्येकमपि वञ्चितः स्वीयम् अधिकारं प्राप्नुयात्। एतदर्थं विकसितभारतसङ्कल्पयात्रा सञ्चाल्यमाना अस्ति। असमराज्यस्य राज्यपालः गुलाबचन्दः कटारिया अथ केन्द्रीय राज्यमन्त्री डॉक्टर जितेन्द्र सिंहः अद्य गुवाहाटीनगरे ई-गवर्नेन्स् इत्येतं विषयम् अधिकृत्य द्विदिनात्मकं क्षेत्रीयं सम्मेलनम् उद्घाटयेत्। आङ्किकीयपरिवर्तनमाध्यमेन जनाः शक्ताः भवेयुः, तदर्थम् अथ प्रधानमन्त्रिणः सुशासनदृष्टिं प्रवर्तयितुं DARPGT द्वारा एतद्विदिवसीयं सम्मेलनम् आयोज्यमानम् अस्ति। एतस्मिन् सम्मेलने 8 पूर्वोत्तरराज्यानि अथ पूर्वीयक्षेत्रस्य राज्यचतुष्टयं सम्मिलितम् अस्ति। क्षेत्रीयसम्मेलने अत्र विभिन्नेषु विषयेषु आधृतानि 7 सत्राणि आयोजयिष्यन्ते। सम्मेलनस्य मुख्यम् उद्देश्यं सार्वजनिकप्रशासने नवाचाराणाम् अनुभवसंविभाजनम् अस्ति। सहैव जीवनस्य गुणवत्तायां परिष्करणाय, भविष्यगतेषु सार्वजनिकसमाधानेषु परिवर्तनं, सुशासनादिकं च समेधितुं राष्ट्रिय-राज्यस्तरयोः सार्वजनिकप्रशासनसङ्घटनानाम् एकस्मिन्नेव मञ्चे समानयनम् अपि सम्मेलनस्य उद्देश्यम् अस्ति।
केन्द्रीयः स्वास्थ्यमन्त्री डॉक्टर मनसुख माण्डवियाः राजधान्याः दिल्ल्याः संस्थानचतुष्टये युगपदेव नूतनाः चिकित्सासुविधाः उद्घाटितवान्। एतत्क्रमे डॉक्टर मनसुख माण्डवियाः लेडी हार्डिंग इति चिकित्सालये पीडितेभ्यः आपत्कालिकदुर्घटनापरिसरम् उद्घाटितवान्। सफदरजंग चिकित्सालये सह अत्याधुनिकं स्पोर्ट्स इंजुरी सेंटर इति खेलक्रमे दुरापादितं दुर्घटनाकेन्द्रम् उद्घाटितवान्। तावत् स्वास्थ्यमन्त्री राम मनोहर लोहिया चिकित्सालये प्रशिक्षणरतेभ्यः चिकित्सकेभ्यः छात्रावासम् अथ राजकुमारी अमृत कौर चिकित्सा महाविद्यालयस्य नवपरिसरं समेत्य छात्रावासमपि लोकार्पितवान्। प्रायः 1,000,000-मूल्यव्ययेन निर्मिता चिकित्सा सुविधा दिल्लीं समेत्य तन्निकटवर्तिराज्येषु स्थितेभ्यः जनेभ्यः महदुपकारकं स्यात्। अत्रान्तरे स्वास्थ्यमन्त्री उक्तवान् यत् केन्द्रप्रशासनेन चिकित्सासुविधाः समेधिताः सन्ति, येन जनाः अल्पमूल्येन एव गुणवत्तापूर्णम् उपचारं प्राप्नुवन्तु। स्वास्थ्यमन्त्री एतदपि उक्तवान् यत् शीघ्रमेव 6 नवाः अखिलभारतीयायुर्विज्ञानचिकित्सालयाः अपि लोकार्पयिष्यन्ते। अयोध्यानगर्यां श्रीरामजन्मभूमि तीर्थक्षेत्रस्य महासचिवः चम्पतरायः कैलिफोर्नियातः दानरूपेण भक्तैः प्रदत्तं रोगिवाहनं हरितध्वजप्रदर्शनपूर्वकं सञ्चालितवान्। एतस्मिन् अवसरे महासचिवः चम्पतरायः उक्तवान् यत् साधूनां शिष्यैः एतत् रोगिवाहन शववाहनद्वयं नगरनिगमाय समर्पितम् अस्ति। दिल्लीं राष्ट्रीय राजधानी क्षेत्रं समेत्य समग्रे उत्तरभारते शैत्यप्रकोपः प्रवर्धमानः अस्ति। ऋतुविज्ञानविभागानुसारेण अधुना अपि शीतवायोः प्रकोपः अस्ति। विविध राज्येषु निहारकारणेन सामान्यं जनजीवनं महद्दुष्प्रभावितम् अस्ति। भारतीयः लक्ष्यवेधकः वरुण तोमरः एशिया ओलिम्पिक क्वालिफिकेशन इवेंट इत्यत्र स्वर्णपदकं विजितवान्। वरुणः 10 मीटर मिते एयर पिस्टल वर्गे प्रथमं स्थानम् अवाप्य न केवलं स्वर्णपदकं जितवान्, अपितु देशाय ओलिम्पिक क्रीडा सम्बद्धं विशेषवर्गमपि अधिगतवान्। एतस्यामेव स्पर्धायां भारतेन स्वर्णपदकेन सह रजतपदकमपि जितम्। भारतस्य अर्जुन चीमाः रजतपदकार्जने सफलतां प्राप्तवान्। तत्रैव वरुणः, अर्जुनः, उज्ज्वलः च दलस्पर्धायां स्वर्णपदकं विजितवन्तः। एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। दुनिया की